गुरुसाक्षात्तरं ब्रह्मा तस्मै श्रीगुरुवे नमः श्रीगुरुभ्यो नमः हरिः ओम् ओम मुक्ताब्धमहेमनेदवच्चाय मुखे श्रीक्षणैः युक्ताविन्दरिबद्धरत्नमग्रहान्तत्वार्थवर्णात्मिकां गायत्रीं प्रदाभ्यां सुगदां सुब्रह्मकपालं गदां शङ्खं चक्रमदारविन्दयुगमस्तैव हन्तिं भजे ओम ह्रीङ्कारासर्गपितानसकां सहुलीङ्ग्लामि प्रदैं सवर्णामरधारिणं वरसुतो धतत्रत्वज्जलां दैवस्तकपाशं कुशरां षड्भूषितामत्फलां त्वं हरीन्द्रप्रां परात्प्रकलां श्रीचक्रसञ्चारिणीं ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः ओम देवी मातृवेन्द्रदेवास्तां विश्वरूपाः पशवो पतन्ते सा नवमन्त्रे समोर्जन्तहारा देवकृपाकृष्णानवष्टदे द्वयं मुहूर्तः सुमुहूर्तोऽस्तु सुमुहूर्तकाले सूर्यादिनवानग्रहाणां विग्रहः अत्यन्तानुकूलितः प्रसिद्धिरस्तु शिवो नाम रूपाभ्यां या देवी सर्वमङ्गलः दैवसंस्वासन्तां सर्वतो जयमङ्गलं शुक्लां प्रथमं कृष्णं जयवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये तदेव लग्नं सुरं तदेव ताराबलं चन्द्रबलं तदैव विद्याबलं देवबलं तदैव लक्ष्मीपदैं नमामि यत्र योगीश्वरो कृष्णो यत्र पार्थोरुद्रः तत्र श्रीर्विजयो भूतद्रवाणी तन्महासदे सकलकल्याण भाजनं यत्राय देवहस्तमसं चमुजामि सनमरिं सर्वदा सर्वकार्येषु नास्तते च मङ्गलो येषां प्रदेशतोपवान् मङ्गलाय तमरैलापस्तेषां देशतेषां कुतस्तेषां राभवः येषां नस्यामो हृदयास्तोजनात्मनः दातारं नृतंपदां लोकाभिरामः श्रीरामं भूयो भूयो नमाम्यः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते लक्ष्मी नारायणाभ्यं नमः महेश्वराभ्यं नमः वाणीनिगताभ्यं नमः श्री पुरन्दराभ्यं नमः अनन्तति विशिष्टाभ्यं नमः श्री सीतारामाभ्यं नमः ब्राह्मणेभ्यो नमो नमः अपवित्रो पवित्रो वा सर्वास्तङ्गतोपवः स्त्रेत् पुनरेकाक्षम् सभाभ्यां गुरुदेहि सुचिर्भवतु आजन्यास्तो वच्चार्याय स्वाहा स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः अष्टाय नमः मधुराय मधुरिक्रोय नमः वामनाय मधुराय ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरसाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः मृताय नमः शापाय नमः अदाक्षाय नमः नमस्काराय नमः तथा मंजनाय नमः उपेन्द्र हरे श्री कृष्ण परब्रह्मणे नमो नमः तिष्ठन्तु विचाराय यते भवभारकाय यते समृद्धिन ब्रह्मकर्म समारभेदोमुः वभवं सुभावं महाविजनः तवहं सत्यवं तत्सर्वरे एव गोदेवस्य धीमहि यो नमः प्रचोदयात् माभो जयधर्मदं ब्रह्मभवस्सर अंदर ममांको नमस्कारं చేయండి मम उपादो दक्षित भार परमेश्वरमध्यस्या परमेश्वरवीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णोराज्ञाय प्रवर्तमानस्य ब्रह्मणः द्वितीय प्रहरार्थे श्वेतमनः कल्पे वैवस्वत्मन्वन्तरे कलयुगे प्रथमपादिजं भवद्वीपे भरतवर्षे भरतखण्डे मेरोण दक्षिणदिग्भागे श्रीशैलस्य उत्तरीशान्य प्रदेशे कृष्णा गोदावरीयोर्मध्यदेशे अस्मिन् श्रीमन्मः गंगा भवानी समेत ज्ञानलिंगेश्वर स्वामी देवता वैद श्रीमः नंदीश्वर स्वामी देवता दिव्यपाचनार सदास्मिन् वर्तमान व्यवहारिका चात्रवाणेन स्वस्थ श्रीमंगलकरा श्री क्रोधी नाम संवत्सरे दक्षिणायन महापुण्यकाले शरद ऋतुवे कार्तिक मासे कृष्णपक्षे त्रयोदशी तिथ्यां शुभ नक्षत्रे स्वाति नक्षत्रे शुभयोग शुभगणे मंगल बृहस्पति वासरे प्रयुक्ते शुभ नक्षत्र शुभयोग शुभगणे मंगल विशेषण विशिष्टायां शुभदौ श्रीमान सुमनः गोत्रोद्भवस्य गोत्रोद्भवस्य कृष्णारेड्डी नामधेयस्य नर्मदा नामधेयस्य विनय नामधेयस्य यशवंत नामधेयस्य सर्वकुटुंबानां कोइनोर गोत्रोद्भवस्य कृष्णारेड्डी नामधेयस्य सरस्वती सुविधा नामधेयस्य वर्षिता नामधेयस्य सर्वकुटुंबानां गोत्र कोइनोर गोत्र एरणाम गोत्रोद्भवस्य जोलकंडी जीवन रेड्डी नामधेयस्य धर्मपत्नी संध्या नामधेयस्य सिद्धार्थ रेड्डी नामधेयस्य सात्विक रेड्डी नामधेयस्य कुटुंबानां ऋष्यशृंग गोत्रोद्भवस्य रामकृष्ण नामधेयस्य सुहासिनी नामधेयस्य श्रीनिधि नामधेयस्य नागमणि नामधेयस्य सहकुटुंबानां रेचल गोत्रभस्य पारबल श्रेष्ठ नामधेयस्य धर्मपत्नी सुनिधा नामधेयस्य कुमार्याः अक्षरा नामधेयस्य मातृः चक्रम नामधेयस्य सहकुटुंबानां तथा पांचाल गोत्रभस्य मठबल हरिशंडाव नामधेयस्य सर्वपत्नी सुविधा नामधेयस्य साई नामधेयस्य विष्णु नामधेयस्य सहकुटुंबानां मठबल गोत्रभस्य कवली गोपाल राम नामधेयस्य सर्वपत्नी अहल्या नामधेयस्य प्रताप नामधेयस्य रजनी नामधेयस्य हरदी नामधेयस्य हानिका नामधेयस्य उपेन्द्र नामधेयस्य स्वाति नामधेयस्य ज्ञानेश्वर नामधेयस्य सहकुटुंबानां मेरी एरणाम गोत्रोद्भवस्य श्याम सुंदर नामधेयस्य धर्मपत्नी रजिता नामधेयस्य बहुनल गोत्रोद्भवस्य दिनेश रेड्डी नामधेयस्य लक्ष्मी भवानी नामधेयस्य तारक रेड्डी नामधेयस्य सिद्धार्थ रेड्डी नामधेयस्य सिद्धार्थ रेड्डी नामधेयस्य सहकुटुंबानां पंचमण्डल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य राजेश्वरी नामधेयस्य नवीन कुमार नामधेयस्य सहकुटुंबानां मुदनोर गोत्रोद्भवस्य श्रीलता नामधेयस्य अखिला नामधेयस्य
लोकेश नामदेस्य सर्वकुटुंबानां ततः कमंडल मौर्षगोत्रोद्भवस्य जल्ला श्रीनिवास राव नामदेस्य भवानी नामदेस्य संदीप कुमार नामदेस्य मौनिका नामदेस्य सर्वकुटुंबानां ततः श्रीमान गोत्रोद्भवस्य पिप्पल गोत्रोद्भवस्य श्याम सुंदर नामदेस्य रूपा नामदेस्य साई नित्या नामदेस्य साई कुमार नामदेस्य सर्वकुटुंबानां ततः वैकुंठ गोत्रोद्भवस्य विजयलक्ष्मी नामदेस्य श्रीनिवास नामदेस्य सर्वकुटुंबानां ततः सहकुटुंबस्य सभान्धवस्य सभातृकस्य श्रीमान गोत्रोद्भवस्य सर्वकुटुंबस्य सभान्धवस्य विश्वात्मकुंड गोत्रोद्भवस्य ब्रह्मल वेंकटरमणाचार्य नामदेस्य पत्नी कलावती नामदेस्य कुमार्याः विनोद कुमार नामदेस्य धर्मति विद्याश्री नामदेस्य कुमार्याः दाक्षिण्य नामदेस्य सर्वकुटुंबान् विदेवनस्य श्रीकांत नामदेस्य सर्वकुटुंबानां ततः नमस्कारं చేస్తూ అందరూ చెప్తూ ఉండండి మమ సహ కుటుంబానాం సహ బాంధవానాం సహ భాతృగానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య అష్టైశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం చింతిత మనోరథ ఫల సిద్ధ్యర్థం మమ నిర్వర్తిత వృత్తి ఉద్యోగ వ్యాపార వ్యవసాయ సకల రంగేణ సర్వరంగేణ దినదిన ప్రవర్ధమాన యోగ్యత సిద్ధ్యర్థం మమ స్వగృహే లక్ష్మీ పరిహార ద్వారా స్థిరలక్ష్మీ నిత్యనివాస యోగ్యత సిద్ధ్యర్థం మమ స్వగృహే సకల పాడి పంట ధన కనక వస్తు వాహన వస్త్ర రత్న కాంచనాది సకల గోచారాభి అభివృద్ధ్యర్థం మమ సంపూర్ణ దేహ ఆరోగ్యత సిద్ధి ద్వారా దీర్ఘ ఆయుష్యాభి అభివృద్ధ్యర్థం మమ పుత్రస్య పుత్రికస్య పౌత్రస్య పౌత్రికస్య సకల విద్యా పారంగతాభి ఉన్నత ఉద్యోగ ప్రాప్తికర యోగ్యత సిద్ధి ద్వారా విదేశీ ఆగమన యోగ్యత సిద్ధ్యర్థం మమ సర్వకార్య సఫలీకృత యోగ్యత సిద్ధ్యర్థం గంగా భవానీ సమేత జ్ఞానలింగేశ్వర స్వామి అనుగ్రహ ప్రసాద సిద్ధి ద్వారా మనోభీష్ట ఫల సిద్ధ్యర్థం మమ మహా కార్తీక మాస త్రయోదశి త్రయోదశ ప్రదోష వ్రత సమయేన మహా నందీశ్వర స్వామి అనుగ్రహ ప్రసాద సిద్ధ్యర్థం యథాశక్తి నందీశ్వర స్వామి దివ్య పంచామృత అభిషేక పూజాంచ కరిష్యే. నమస్కారం చేసుకోండి, మీకున్న కోరిక చెప్పుకోండి నందీశ్వరుడికి. ఆవాయితాశ్రమే శ్రీ నందీశ్వర స్వామి దేవతాభ్యో నమో నమః. జ్ఞాత్వా తదంగకలశాలాదనకలశేకలశంగంధపుష్పాక్షతైరభ్యస్య ఓం రహస్యముఖే విష్ణుగంధైరుద్రాः సమస్తతః మూలతత్రస్థో బ్రహ్మా మధ్యే మహాత్పురుగణస్పదః మోక్షోదసాగరాः సర్వే సనదీధనాసమేతాः ఋగ్వేద యజుర్వేదో సామవేదో యతర్వణः అంగే త్రిహితాः సర్వే కలశాంభూ సమాసతాः ఆకలశే సుధాపతి పవిత్రే ప్రయుజ్యతే ఉత్తేర్యజ్ఞే సువర్తతే ఆపోవజం సర్వం విశ్వభూతాన్యాపః ప్రాణాపాపః వచ ఆపో నమాపః సంప్రాణాపో విరాడాపో స్వరాడాపో చందాగుష్యాపో జ్యోతిగుష్యాపో యజుగుష్యాపో సత్యమాపో సర్వదేవతాపో భూభో శ్రావంగే జమునే దేవాక్ష్ణే గోదావరి
सरस्वती रमते सुंदरा वेदये सुंदरंगुलायन्तु श्री नंदीश्वर स्वामी देवता दिव्या पंचामृतशेख पूजा पंचपान रतक्षेकरकाः कलशोदकेन पूजा द्रव्येण संप्रोक्तः देवमात्मानं संप्रोक्तः यजमानस्याः सरसाः संप्रोक्तः यत्वां तत्पुरुषात्महे महासंगाय धीमहि तन्नो नन्दिः प्रचोदयात् ॐ तत्पुरुषात्महे चक्रतुण्डाय धीमहि तन्नो नन्दीश्वरः प्रचोदयात् श्री नन्दीश्वर स्वामिने नमः जय नन्दनप्रभवः नमस्ते कुमारपात्मके सुधाकर समर्पयामि वन्दे शम्भुमापदं सर्वं वन्दे जगद्गारं वन्दे पन्नगभूषणं प्रगदं वन्दे सुरामदे वन्दे सुरसाङ्गलग्नेन वन्दे भगवन्तप्रियं वन्दे भक्तदाश्रयजवर्धनं वन्दे शिवशङ्करं श्री गंगा भवानी शब्दज्ञानेश्वर स्वामी देवता श्रीदा श्री नन्दीश्वराय नमः जय नन्दनप्रभवः नमस्ते कुमारपात्मके शुद्धात्मनीयं समर्पयामि तदा पंचामृतदेवताः पाण्डवदेवता पंचपाण्डवदेवता पूजां करिष्ये ओम आप्यायस्व समेतुते विश्वदस्वमवृष्टियं भवावाजस्स संगते ओम श्रीमन्महा पंचामृतपाण्डवदेवताभ्यो नमो नमः पंचामृतदेवताभ्यो नमो नमः पंचमानवशास्त्रान् देवताभ्यो नमः यस्य समेत विश्वदस्वमृष्टिं भवावसंगते क्षीरेण ओम भूर्भुवः क्षीरमावाहयामि स्थापयामि पूजयामि ओम दधिक्रामणाकारि संजुष्टानस्य सवाजनः सर्वपि नमप्रदायिनं स्थार्थतो दधिना आवाहयामि स्थापयामि पूजयामि शुक्रमसीदो दसीदे जोसीदे भवः सन्तनतचन्द्रः सूर्यस्रश्मिभयामि ओम आद्यमावाहयामि स्थापयामि पूजयामि मदवाधारतागतमदक्षन्दसन्दवः माद्वीर्यन्नस्सत्तौषधैः मदरक्तमदस्य मदप्राप्तिप्रजापते ज्वरस्तन्तः दीर्घावो भवन्तरः इति मदनामावाहयामि स्थापयामि पूजयामि स्वाधुपैस्यजागणे स्वादङ्ग्रे स्वावैद्राम्णे स्वादमित्राय मनाय वायुवे बृहस्पति मदभागमदाभ्यः शङ्करेण भौम्यति शङ्करमावाहयामि स्थापयामि पूजयामि आपणैर्यावलाक्षाय च पुष्पणे बृहस्पति प्रसदास्तामञ्चत्वगंसः फलोदगंसावाहयामि स्थापयामि पूजयामि पञ्चामृतपाण्डवधिष्ठानदेवताभ्यो नमो नमः आवाहयामि स्थापयामि पूजयामि श्रीते प्रणस्त्वाक्षिषं प्राणमेन देहि भवञ्जपस्येम सुरमित्रं दामनदेव्यानुस्ते प्रथमे प्राणां प्रभावः प्राणानेव दस्तर्मक्वैतावैत श्रीमन्मः पंचपाण्डवपञ्चामृतपाण्डवधिष्ठानदेवताभ्यो नमः सर्वभवतो वसुभवसुब्रह्मः विरासनं कुरु शुद्धोदकस्नानापोष्टाम्यवः तारभोज्येदानमहिणे चिक्षेव सुब्रह्मोदरसवाजनसदैर्मोदस्मानमोशिक्षेजुदा आपोजनशुद्धोदकस्नानसर्प्यं श्रीमानं चितां समर्पयामि विघ्नविदार्थे अक्षतां समर्पयामि निद्रां समर्पयामि कुंकुमार्चनमिदप्यामि श्रीगन्धं कुंकुमार्चनां समर्पयामि आजनेते प्रायनेतृवानो हन्तु पुष्पणीरधात्पुररेकानि समुद्रस्य गृहविन्दुसम्प्राप्ते पुष्पक्षतां समर्पयामि पुष्पैः पूजयामि ॐ श्रीमन्महादेवदेवताभ्यो नमो नमः ॐ ब्रह्मणे नमः ॐ ब्रह्मणे नमः ॐ अच्युताय नमः ॐ सर्वज्ञाय नमः ॐ सरासिराय नमः ॐ विकर्तनाय नमः ॐ परमेष्ठे नमः ॐ जनार्दनाय नमः ॐ वामदेवाय नमः ॐ भगवते नमः ॐ सवित्रे नमः ॐ लोकेशाय नमः ॐ मदोक्षाय नमः ॐ शङ्कराय नमः ॐ दुष्टवे नमः ॐ भूष्टवे नमः ॐ प्रजापते नमः ॐ विष्णवे नमः ॐ शिवाय नमः ॐ अस्तोष्पदे नमः इति पंचपाण्डवपञ्चामृतपाण्डवधिष्ठानदेवताभ्यो नमो नमः नानाविध परिमलपत्रापुष्पाक्षतपूजां समर्पयामि धूपमिति धूपं वनस्पतिभवेर्दिवे नानागन्धैः सुसम्मतः आग्रे सर्वदेवानां धूपोऽयं दृश्यताम् श्रीमन्महा श्री आवाय पंचपाण्डवधिष्ठानदेवताभ्यो नमो नमः ओम श्रीमन्महा पंचपाण्डवपञ्चामृतधिष्ठानदेवताभ्यो नमो नमः सुगन्धपरमन्दोमाग्रापयामि घंटानादं श्रावयामि साजोयवर्तसंयुक्तोपचना योजतं प्रियो प्रहारमङ्गलं देवन्द्रैलकतं रामः भक्तं प्रेष्यं देवाय परमात्मने रायमनर्गाद्गोर दिव्यदशनमोस्तुते पंचामृतपाण्डवधिष्ठानदेवताभ्यो नमः सुगन्धपरमन्दोमाग्रापयामि घंटानादं श्रावयामि साजोयवर्तसंयुक्तोपचना योजतं प्रियो प्रहारमङ्गलं देवन्द्रैलकतं रामः भक्तं प्रेष्यं देवाय परमात्मने रायमनर्गाद्गोर देवदत्तम प्रत्यक्ष देवदत्तम सुधाकर समर्पयामि नैवेद्याय कः ओम भूर्भुवः कुछ बेल्लम मुक्किवरा కొంచెం వేయొచ్చు ఓం భూర్భువః ఓం భూర్భువః ఓం దత్తవరే ఏర్మకో దేవస్య ధియో జనః ప్రచోదయాత్ మహాదేవ దేవతాభ్యో నమో నమః आवाय सर्वे पंचपाण्डवधिष्ठान देवता गुणा निवेदयं प्राणाय स्वाहाय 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 ब्रह्मणे स्वाहा मध्यमते ब्रह्मणं शापयस्तस्तो भारतं
मुखे सुधाजनयं समर्पयामि मुखे वसकर्पूरेण नागवल्ले दलिगतमुक्तानुक्तामुरा पुष्पकदां समर्पयामि कर्पूरमङ्गलनीराजनं कृत्वा ओम श्री नमः आवाहित सर्वे श्री पंचपाण्डवधिष्ठान देवताभ्यो नमो नमः ओम नमः शिवाय हर हर महादेव पंचपाण्डवधिष्ठान देवताभ्यो नमः ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिब्रह्म शुभो मे अस्तु सदा शुभं पंचपाण्डवधिष्ठान देवताभ्यो नमो नमः नमस्कार कुसुमाञ्जलिं समर्पयामि समुच्चारणमुक्त पूजा क्रियासनसम्पदं यद्यज्ञं महादेव मन्त्रेण क्रियान् भक्ते महादेव यत्पूजितं महादेव परिपूर्णं तदास्तेन यज्ञ नमः भगवान् सर्वात्मकः पंचपाण्डवधिष्ठान देवता दिव्यानामहेन दास्तन्पाशुसौनर्थे पुनरागमनाय च इति ओम संजमे मे जमे वेंजमे नमकामजमे कामजमे समसजमे भद्रजमे श्रीतमे वसजमे सजमे भगजमे धर्मजमे इंदाजमे ताजमे जीवनजमे रुदिजमे विष्णुजमे महाजमे संवेजमे नाहत्रजमे सूजमे वसुजमे सेरजमे लयजमे आर्द्रजमे अमृतजमे क्षुंजमे नामे जमे जीवासुजमे दीर्घात्मजमे नमित्रजमे भयंजमे सुगंजमे जैनजमे सूजाजमे सुदिरंजमे ओम शांति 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 ओम नमः भगवते रुद्राय ओम नमस्ते रुद्रमण्यवतोदशवे नमः नमस्ते अस्तु तन्मने माहव्यां तदे नमः यादास सर्वतराजमं भववदे नमः सवासव्या यातपदया नो रुद्रमणया यादे रुद्रासवातनो राघोरापापगासने तया नस्त्रवासतमया गृहन्ता विशाखसीः यामिशङ्करिषन्तस्ते एव प्रशस्तवे स्वाङ्गिकृतात्मैकं सेः प्रशंसकतो चवे नमस्तात्वा गिरिशात् सावधामसे यदा नः सर्वमिज्जगदस्मकं समना असतो अद्य वर्धवक्ता प्रथमो देव्यो विशको अहीकुच्च सर्वाण्यभै सर्वाजया सदान्यः असो यस्ताम्रो अर्षवतपुस्सङ्गलः एते मागुरुभ्रवितो दिक्षुः सदा सहस्रो ईशागुन्ये रयीमहे असभ्यो सर्पतनीलग्रीवो विलोहितः उदयनं गोपाद्रषण्णदहार्यः उदयनं विश्वाभूतान् सदृष्टावडियादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधस्सत्वानन्देभ्यो गणनमः प्रपञ्चरमणस्तमव्योरात्नियोज्ञा याचतस्तजवः प्रातः भगवोप अवदत्रं सहस्राक्षिपदेशुदे निशर्यशल्यानमुकामस्तमनाभुव विजन्नः कपतनाविजल्याभानभागं मुत अनेशन्नशेषव आपुरशविषन्दतिः यातैः कुर्मेदुस्तमहस्ते भवोपदेतनः तयास्मान् विष्णुदस्यामैक्मत्रिभुजा नमस्ते स्वायुधाजानातदाय दृष्टवे उभाभ्यां तदे नमो भावभ्यां तदन्मने करिते धर्मत्रस्मान् भृक्तविष्णुतः अदश्रुतस्तवारयस्मनदेहि नमः शम्भवे नमः नमस्ते भगवान् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये निशान्तपतये नमो नमो वृक्षेभ्यो ऋगेशभ्यो पशूनां पतये नमो नमो सस्पञ्जराय श्रीमते पतीनां पतये नमो नमो बभ्रूषाय विद्योदने अन्नानां पतये नमो नमो हरिकेशाय वेदने उत्तानां पतये नमो नमो भवस्येत्य जगतां पतये नमो नमः रुद्रागतां क्षेत्राणां पतये नमो नमो सूर्याय हन्याय वराणां
पतये नमः रोहिताय स्तवते वृक्षाणां पतये नमो नमः मन्त्रे वाणिजाय रक्षाणां पतये नमो नमः भवन्व्यवस्थितवसतीनां पतये नमो नमः उच्चैर्घोषाय ब्रह्मेते वृत्तीनां पतये नमो नमः नमसहमानाय दिव्याधनीयाव्याधीनां पतये नमो नमः कुकुबाय निशङ्गने स्तेनानां पतये नमो नमः निशङ्गने चेदमते तस्कराणां पतये नमो नमः वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमः निचेरवे प्रजाराय अरण्यानां पतये नमो नमः सुगाविद्योषुगागुंसभ्योत्तरां पतये नमो नमः सुभज्योनक्तञ्जरक्तञ्जुन्दानां पतये नमो नमः विष्णेजने गिरिजाराय गुरुञ्जानां पतये नमः सुमभ्योधन्मानेभ्यस्तवो नमो नमः आतन्मानेभ्यः भक्तानेभ्यस्तवो नमो नमः आयुष्यभ्यस्तवो नमो नमः सभ्योदभ्यस्तवो नमो नमः आदिनभ्यस्तयानभ्यस्तवो नमो नमः स्वाभ्योजागृतभ्यस्तवो नमो नमः षट्भ्योदावदिभ्यस्तवो नमो नमः अश्वेभ्यो अश्वपदिभ्यस्तवो नमः नमो आव्याधनीभ्यो विविध्यभ्यस्तवो नमो नमः ग्रामसपदिभ्यस्तवो नमो नमः वृत्तेभ्यो वृत्तपदिभ्यस्तवो नमो नमः व्रातेभ्यो व्रातपदिभ्यस्तवो नमो नमः गणेभ्यो गणपतिभ्यस्तवो नमो नमः विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः प्रचल्लकेभ्यस्तवो नमो नमः हृदयपदिभ्यस्तवो नमो नमः हृदयेभ्यो हृदयपदिभ्यस्तवो नमो नमः सेनाभ्यस्तवो नमो नमः चक्रप्रसङ्गहित्रभ्यस्तवो नमो नमः चक्षुभ्रदकारेभ्यस्तवो नमो नमः कुलारेभ्यः कर्मारेभ्यस्तवो नमो नमः पुण्यस्तेभ्यो निधानेभ्यस्तवो नमो नमः चक्रप्रदन्मकर्भ्यस्तवो नमो नमः मृगायेभ्यो शनिभ्यस्तवो नमो नमः शभ्योसपदिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च कंठाय च नमः कपत्ने सप्तकेशाय च नमः सहस्राक्षाय समेत नमः गिरिजाय च वित्ताय च नमो नीलकलाय च समदये नमो अस्वाय च वामनाय च नमो बृहते च वर्गे च नमः मुद्धाय च संवर्धने च नमो अग्रियाय च मठमाय च नमो आदवे च दिराय च नमः शीघ्रियाय च दिव्याय च नमो भूम्याय च शून्याय च नमः स्रोतस्याय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च प्रजाय च नमो मध्यमाय च प्रल्पाय च नमो दिव्याय च विद्याय च नमो लोभ्याय च विद्याय च नमो याभ्याय च केशाय च नमो गुरुभ्याय च गद्याय च नमो लोभ्याय च संज्ञाय च नमो कन्याय च गद्याय च नमः श्रवाय च मृतवाय च नमः सुदेनाय च सुभदाय च नमः सूराय च प्रबन्धते च नमः वरमणे च प्रबन्धते च नमो भीमने च प्रबन्धते च नमः सूराय च रूपसेनाय च नमो विद्याय च रण्याय च नमः दुष्टने च ब्रह्मजाय च नमो भूताय च महिताय च नमो सिंहने च नमस्ते च नमः तेजने च वेदाय च नमः मायनाय च ब्रह्मणे च नमो दुत्याय च सत्याय च नमो गात्याय च नित्याय च नमः सूर्याय च रस्याय च नमो नाथाय च वेदाय च नमो भूत्याय च भट्याय च नमो वर्ष्याय च वृष्याय च नमो मेघ्याय च विद्युत्याय च मीद्र्याय च सत्याय च नमो वात्याय च श्रीष्म्याय च नमो वास्तवाय च नमो हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च नमाय च नमः सिंहाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो अग्रे गणीये च नमः उच्चेभ्यो हरिकेभ्यो नमः ताराय नमः शम्भवे च योभवे च नमः सिंहाय च नमः यक्षाय च नमः शिवाय च नमोदराय च नमः तेभ्याय च भूयाय च नमः पार्याय च वार्याय च नमः प्रत्रयाय च वत्राय च नमः आद्रयाय च राध्याय च नमः स्वस्याय च भैन्याय च नमः सगत्याय च प्रवक्याय च नमः कन्याय च प्रवद्याय च नमः केन्द्राय च कीनाय च नमः प्रबन्धने च प्रबन्धये च नमः भोज्याय च रुच्याय च नमः सत्याय च गात्याय च नमः कात्याय च गत्वाय च नमः व्याय च नमस्याय च नमः बान्धुर्याय च रुच्याय च नमः युक्त्याय च हरित्याय च नमः रोह्याय च रोह्याय च नमः वन्याय च प्रबन्धयाय च नमः प्रकरणाय च प्रबन्धने च नमः कीर्तिय च सत्यते च नमो वक्रियेभ्यो देवानागं हृदयेभ्यो नमो विच्छन्नकेभ्यो नमो विच्छिन्नकेभ्यो नमानिरतेभ्यो नमामि वक्केभ्यः रामे अन्नसुतदेधर गण्णे नमोविदां एकां प्रजां एकां प्रजन्नाम धर्मावो एकां कीर्तनां भवतो याते रुद्राजवादमोदवादुस्वाहवेदये युवारुद्रस्य वेदये दयानो मृजीवसे एवं रुद्राय तपसे गवर्धने वीराय ब्रह्मणा महेमदमेदान संजद्भवते संचतुष्पदे विष्णुं विष्णुग्रामे स्पन्हान्द्रान् रुद्राद्रमे स्पृदिक्षेत वीराय नमसा विदेवते चञ्चयोच्चा मनोराय जीवदस्यामदवृद्रवणीतो मानव महन्तर्दमानः आध्वरम्भान् हुक्ष्यतर्दमान् हुक्ष्यतम्मो मनोदेहि ब्रह्मोतमानं प्रिया मानस्तनभो रुद्ररीशः मानस्तोके तनयमानो ऐषमानो भोजमानस्ते श्रीर्यः वीरान्मान रुद्रभावितवदिष्यन्तो नमसा विदेवते आराधने गोपुरुषाग्ने चेद्वीरास्मनमस्मेते अस्तोराच्या चरणचदैवा पुर्यादासन शर्म यच्छद्विवरः आहं तुहि सदङ्गर्तवानां प्रकन्नभेवत पुत्रं गुणादित्रे स्वास्मैवतो सेनाः पर्णोर्गस्य
वर्णवर्णस्य तरफणक्तपरित्वेषश्चतुर्मतीरगायो वस्तिरामग्वस्तनुष्णमीर्वस्तोकाय धनया जनया वेदस्तमसवदवो समना भव प्रविप्यमाय दिनदाय कृतमसर्चनाकं विप्रदागहि विकल्पहितोय नमस्ते हस्तमगमहायास्ते दासरुण्यादेवन्ये वन्दताः सहस्रानहस्रमन्तवेदयः दासानीशानहमगणतिर्मुखाकृति सहस्रानहस्रजो युरुदाभूम्याः एकाहंसप्रयोजने ब्रह्मानिर्मते अस्मिन् महत्यन्नमे परिचये भवादे नीलग्रीवादिघण्टादाक्षमातराः नीलग्रीवादिघण्टादिवमुद्रपस्तदाः हे वृक्षे सस्मिञ्जरा नीलग्रीवा विलोहितः हे भूतानां तथा सुरासः प्रवर्तनः हे अन्ये सुविद्धेतमातुर्दोजरान्नो हे पदामृतक्षरवृद्धाभ्युपितः हे तीर्थाकृतसुरन्तोसृकावन्तो एतावदच्च भूयाकृतश्च दिशो रुद्राविदस्तरे तेषां सहस्रयोजने वदन्मा निर्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवेशामन्नमशम समस्तेभ्यो दशपादे दश दक्षिणा दशपदे दशवोत्वा तेभ्यो नमस्ते नमोऽयन्तु तेयं देवतम्बो जन्मे ददामि त्रयम्बकं यामहे सुगन्धिं पुष्टिवर्धनं गुरुवाग्मनाद मृत्योरुक्षेमामृतादो नमः शिवाय ओम नमः शिवाय ओम यज्ञांस वसदेशोस्त्वा भुवनाधिवेशा तस्मै रुद्राय नमो अस्तु हे देवा समैतां वाचा मुक्त्योरुक्षाय हस्तवे तां यज्ञेतमाजामहे मुक्त्वे स्वाहा रामानन्दरुद्रामाशान्तकः हेनानेन आप्यायस्व कृष्णवे मुक्तिर्मे पाहीम् ओम ओम शान्ति ओम नमोराहीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरत्पुनः स्वस्तर्मानुदेभ्यः ऊर्ध्वं विगातवेदनं तन्नो अस्तत्रिपदे तन्त्रस्पदे ॐ शां दृश्यां ॐ सहस्रहीरुषा पुरुषः सहस्राक्ष सहस्रपात् प्रभोरिं विश्वतावत्वा अस्य विश्वध्वजाङ्गुलं पुरुषघेवेदघं तरणो यद्भूतं यस्तु भव्यो उदाहुरध्वशेषाः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुञ्ज पूरुषः पादोऽस्य विश्वभूतानि प्रमादस्यां सन्निवे प्रमादोत्साहे पुरुषः पादोऽस्यः भवात् पुनः ततो विष्णन् भक्रामतो तदनामसने अपि तस्मात् विराजो अधिपूरुषः तथातोऽत्यरिच्यता पश्चात्मो नभवः देवायज्ञमतन्वत वसन्तोऽस्य जनाभ्यो गीष्मैष्मर्चरद्भिः सप्तास्यासन्तरितयः यथप्रसङ्गपुटाः देवायज्ञं सन्मानाः अवध्नं पुरुषं वसुमो तं यज्ञं बर्हिः प्रोक्षन्न पुरुषं यातमकृतः येन देवाय सन्ता साध्यावसयुक्तये तस्माद्विज्ञातरोतः सुजत्सामान्यग्नरे गन्धागुंधेग्नरे तस्माद्ध्याताधाव्यः यत्पुरुषं विदुः तद्राव्यकल्पयन् मुखं चमत्सरो बाहुरूपादावुच्यते ब्राह्मणोऽस्यागमादीतु बाहुराजन्यकुटः गुरुदुरस्य श्रेष्ठः पद्यामं शूद्राजायतः चन्द्रमामनजो जातः कृष्णो सूर्योधायतः मुखान्तरिक्षाग्निश्च प्राणाध्वायतः नाभ्या आदिदन्तरिक्ष्मां विष्णोभ्यो नमोस्तदा पद्यां भूमिर्भिस्तोत्रादो लोकाकल्पयन्नो वेदाहमेनं पुरुषं महन्तोऽहम् आदित्यवर्णं नमस्कृतारे सर्वाणि लोकानि विचित्रवीरः नामानि पुत्रादसन्निरास्ते ॐ नमः शिवाय ॐ नमः शिवाय राधा पुरस्ताद्यपदाधार चक्रप्रविद्वान्मृतः स्वतस्रः तमेवं विद्वानमृतः भवति नान्यपन्दायनाय विद्यते ॐ दत्तयोरावीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्ति
स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं निगातवेशं जन्नास्तिर्भवते चतुष्पदे ॐ शान्ति शान्ति शान्तिः अपोष्टाम्यावहासानो धीरदारः महेरः हेरिकृधयो वस्यवदमोहरतः समाजसंहृतिर्मात्रः अस्माकमावेशज्ञायनदापो नेतान्धः वैश्व सर्वे श्री नन्दीश्वरस्वामिदेवताभ्यो नमो नमः दिव्य पंचामृताभिषेकनन्तरेण इति हरिद्रोदक कुङ्कुमोदक भस्मोदक अभिषेकनन्तरेण शुद्धोदक स्नानं समर्पयामि ओम नमः शिवाय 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 हर हर महादेव हर हर महादेव ओम नमः शिवाय ओम नमः शिवाय सर्वदस्यां दस्यां दस्यां